मंगल पाठ हरे आत्मा स्वस्ति स्वस्ति नायेन्द्र प्रदत्र स्वस्ति नापो स्वस्ति न Santira, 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 Santira,
स्मृतयः शान्ति विश्वदेवाः शान्ति ब्रह्म शान्ति सर्वगं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेव जदा जदा समे हते सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः सतीपुरन्दराभ्यां नमः मातपितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वाग्देवताभ्यो नमः सर्वप्रधान देवता श्री लक्ष्मी नारायणाय नमः सर्वे राधा कृष्णभ्यां नमः सिद्धवत्स सहिताय श्रीमन्मङ्गलमूर्तये महागणाधिपतये नमः सूर्यकेतुरगणाजो भालचन्द्रो गजानन द्वादशेतानि नामानि यावते सूर्यादपे विद्यारम्भे विभाजे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवरणं चतुर्भुजं प्रसन्नवदनं जायेत् सर्वविघ्नोपशान्तये अविर्थनाथसिद्ध्यर्थं पूजितो यासुरासुरैः सर्वविघ्नाहरस्तस्मैगणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणि नमस्तुते सर्वदा सर्वकारेषु नास्ते राममङ्गलम् एषां देहस्तु भगवान् मङ्गलायतनं हरिः तदेव लगनं सुदिनं तदेव तारावलं चन्द्रबलं तदेव बीजाबलं देवबलं तदेव लक्ष्मीस्पते ेषामन्देवरश्चामोदयस्तो जनादनः यत्र योगेश्वरः कृष्णो यत्र पाठो चतुर्धरः तत्र शैव जयोर्मतिर्म अनन्ता चिन्तयन्तो मां ये जनाः परमास्ते तेषां नित्याभियुक्तानां योगक्षेमं वयापनम् अस्मते सकलकल्याणं नाशनं यत्र जायते पुरुषं कवचं नित्यं प्रजां शरणं हरिं सर्वेष्वारम्भकारेषु त्रयस्तु भुवनेश्वरा देवादिसन्तना सत्यं ब्रह्मेशाध्यराधना विश्वेशं माधवं सन्निदन्तपाणी च भैरवम् गुहां गङ्गां मानीमणिकर्णिकां विनायकं गुरुं मानुं ब्रह्मा विष्णुमहेशां सरस्वतीपुणं मानो सर्वकायात् सिद्धये धर्मकायात् सिद्धये अक्षत्पुष्पं गणेशं विकोपं समर्